यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूना विनाशाय च दुष्कृता देवकी परमानंदं कृष्णं वंदे जगद्गुरुं कृष्णं वंदे जगद्गुरुं ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः सन्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्यासमिति प्राहुर्योगन्तं विद्धि पाण्डव न यः सन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगं कर्मकारणमुच्यते योगारूढस्य तस्यैव क्षमः कारणमुच्यते यदा हि निन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्युते उद्धरेदात्मनात्मानं नात्मनात्मावसादये आत्मेव यात्मनो बन्धुरात्मेव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मेवात्मराजितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मेव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृदन्मित्रायुदासीन मध्यस्थे वेश्यबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते योगियुञ्जित् सततम् आत्मानं रहसि स्थितः एकाकी यत् चित्तात्मा निराशीर परिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमात्मनमात्मनः न्यत्युच्छ्रितन्नातिनीचन् चैराजिनपुषोत्तरं तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रियः उपविश्यासने युञ्जात् योगात्मात्मविशुद्धये समङ्काय शिरो ग्रीवन् धारयन् न चलन् स्थिरः सम्प्रेक्षणासिक्काग्रन्तस्वन् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिर्ब्रह्मचारिव्रते स्थितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परः युञ्जनेवं सदात्मानं योगी नियतमानसः शान्तिनिर्वाणपरमां मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैलान्त नैश्चैकान्तमश्नुतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मेन्नेवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त
युच्युत्यते तदा यथा दीपो निवातस्थो नेङ्गते सोमपा स्मृता योगिनो यतचित्तस्य युञ्जतो योगनात्मनः यत्रोपरमे चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन् नात्मनि दृश्यति सुखमात्यन्तिकं यत्तद् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्यात् सुख दुःखसंयोग वियोगं योगसञ्जितं स निश्चयेन योक्तव्यो योगो निर्विण्णचेतसा सङ्कल्पपरमान् कामांस् त्यक्त्वा सर्वाणशेषतः मनसेवेन्द्रियग्रामं विनियम्य समन्ततः शनैश्शनैरुपरमे बुद्ध्या धृतिगृहीतया आत्मसौस्थं वणक्कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चैचलमस्थिरं ततस्ततो नियम् एतद् आत्मन्नेव वशन्नये प्रशान्तमनसं हेनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवम सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वै च मयि पश्यति तस्याहन्न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजन्ते कत्वमासितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तस्साम्येन मधुसूदन एतस्याहन्न पश्यामि चञ्चलत्वा स्थितिं स्थिराम् चञ्चलं हि मणकृष्ण प्रमाथि बलवद्दृढम् तस्याहन्न निग्रहं मन्ये वायोरिव सुदुष्करम् श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहैचलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयतात्मना योगो दुष्प्राप इति मे मतिः वशात्मना तु यतता शक्यो वाक्तुमुपायतः अर्जुन उवाच ऐति श्रद्धयोपेतो योगाचलितमानसः अप्राप्य योगसंसिद्धिं काङ्गतिं कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टश्चिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता नोपपद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते नहि कल्याणकृत्
कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकान् उषित्वा शाश्वतिः समाः शुचिनां श्रीमताङ्गेः योगभ्रष्टो विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयस्सौ सिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मादिवर्तते प्रयत्नाद्यतमानस्तु योगी सौ शुद्ध किल्बिषः अनेक जन्म सौ सिद्धस्ततो याति परं गतिं तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां स मे युक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरु कृष्णं वन्दे जगद्गुरुम्।